ये तु अविद्योपाधिकं जीवत्वं वदन्ति इति ग्रन्थः। तत्र शाङ्करमते ब्रह्मणः एव जीवभावः अविद्यया भवति इति स्वीकृतम्। भास्करपक्षे पारमार्थिक उपाधि योगेन ब्रह्मणः जीवत्वं भवति इति स्वीकृतम्। उपाधिः अचेतनः पदार्थः। यादव पक्षे सन्मात्रं ब्रह्म तत् स्वयमेव भोक्तृ भोग्य नियंत्र रूपेण त्रिधा अवस्थितं भवति इति स्वीकृतम्। यादव प्रकाशस्य पक्षः अत्र भाष्यकारेण उपात्तः वर्तते। अनन्तरम् आरम्भणाधिकरणे उपात्तः वर्तते। भोक्त्रापत्ति अधिकरणे फेन तरंग उद्भूत इत्यस्ति किल, सः वाक्यविशेषः यादव प्रकाश मतानुयायी इत्यपि व्याख्यानं क्रियते। परन्तु अन्यत्र यादव प्रकाश पक्षस्तु इतर उपदेशाधिकरणे अस्ति वा? यादव प्रकाश पक्षः अन्यत्र भाष्ये नास्ति। भवतु अत्र तेषां त्रयाणां पक्षे अविद्याख्य शक्तिः, उपाधि रूपा शक्तिः, भोक्तृभोग्य नियंत्र शक्तयो वा प्रलय काले सन्त्येव। मतभेदेन एताः शक्तयः स्वीकृताः। एतासां शक्तीनां प्रलय कालेपि अवस्थानं स्वीक्रियते। तथापि प्राक्सृष्टे एकत्वावधारणं कथम् इति चेत् नामरूप विभागाभावात् इत्येव व्याख्यानं कृतं तैः। वैषम्य नैर्घण्ये न सापेक्षत्वात् न कर्म अविभागाद् इति चेन्न अनादित्वात् उपपद्यते च विपलभ्यते च इति सूत्राभ्यां जीवभेदस्य तत्कर्म प्रवाहस्य च अनादित्व अभ्युपगमाच्च एतत् सूत्रद्वयं जीवभेदस्य तत्कर्म प्रवाहस्य च अनादित्व प्रतिपादन परमिति अस्माभिरेव पूर्वमुक्तम्। तैरपि तथैव स्वीक्रियते। एतत् सूत्रद्वयं जीवभेदस्य तत्कर्म प्रवाहस्य च अनादित्व प्रतिपादन परम् इति तैरपि स्वीक्रियते। एवं एकम सदैव सौम्यग्राहे एकमेव द्वितीयम् इत्यत्र एकमेव इत्यनेन सजातीय भेद निषेधः कृतः, अद्वितीयम् इत्यनेन स्वगत भेद निषेधः कृतः इति किल उक्तम्। भवतु सजातीय भेदः
भवतु तत्र एकमेव इत्यस्य सजातीयभेदः अर्थः भवतु, सजातीयभेदरहितत्वम् अर्थः भवतु। सजातीयभेदः एकमेव इत्यत्र एकत्वावधारणशब्दः इत्यनेन एकमेव इति भागः स्वीकृतः। एकत्वावधारणम् इत्यस्य सदैव सौम्येदमग्र आसीत्, एकमेव अद्वितीयमिति सर्वं मिलित्वा एकत्वावधारणम् इति स्वीक्रियते चेत् तर्हि एकत्वावधारणम् इत्यस्य तद् श्रुतिवाक्योपात्त एकत्वावधारणम् इति अर्थः स्वीक्रियते। तर्हि एकमेव इत्यनेन सजातीयभेदराहित्यम् उक्तं चेदपि अन्यपदद्वयेन अपि तदेव किल उक्तमस्ति। सजातीयभेदः तथा नास्ति। एवं ब्रह्मणः एव भवतु। सजातीयभेदराहित्यं नाम सजातीयभेदो नाम चेतनत्वेन रूपेण सजातीयभेदः किल। चेतनत्वेन रूपेण सजातीयः जीवः किल। तर्हि ब्रह्मापेक्षया जीवः भिन्नः इति यो भेदः तद्राहित्यम् उच्यते। तद्राहित्यं कथं भवितुमर्हति? अविद्या तु वर्तते किल, अविद्या तु वर्तते किल। अविद्यायां सत्याम् एकत्वावधारणं कथं सम्भवति चेत् अविद्योपाधिकः जीवभावः। तदानीं जीवत्वं नास्ति चेत् नामरूपविभागः नास्ति। ब्रह्म वर्तते, अविद्यापि वर्तते, अविद्याप्रयुक्तनामरूपविभागः नास्ति। अविद्याप्रयुक्तनामरूपविभागाभावात् नाम जीवत्व हेतुभूताय अविद्या सा वर्तते। सूक्ष्मतया जीवभावः वर्तते, सूक्ष्मतया जीवभावः वर्तते इति नोच्यते। अविद्यायाः सूक्ष्मावस्था का भवति? जीवत्वस्य सूक्ष्मावस्था का भवति? जीवत्वस्य सूक्ष्मावस्था अविद्या, अविद्या वर्तते, जीवभावः नास्ति इत्युक्तौ जीवः इति नाम नास्ति, एवं रूपविशेषः नास्ति इति तथैव वक्तुं शक्यते। अथवा एकत्वावधारणम् इति शब्दस्य अचेतनांशः अपि इति शब्देन, अथवा एकत्वावधारणमिति शब्देन अचेतनांशव्यावृत्तिरपि कर्तव्या चेत् सम्पूर्णवाक्यम् एकत्वावधारणमिति स्वीक्रियताम् का अनुक्तिः। तर्हि परमतस्य अस्माकं मतस्य को विशेषः? परमतया स्वीक्रियताम्। तेपि एवमेव किल वदन्ति भवद्रीत्या चेत् एकस्य अनाद्यविद्यया ब्रह्म स्वयमेव मुह्यति एकस्य मते, अन्यस्य मते पारमार्थिक अनादि उपाधिना ब्रह्म स्वयमेव बध्यते। यतः उपाधि ब्रह्म व्यतिरिक्त वस्तुन्तरं नास्ति, उपाधि ब्रह्म व्यतिरिक्तं वस्तुन्तरं नास्ति। अपरस्य मते ब्रह्मैव विचित्राकारेण परिणमते, अपरस्य मते ब्रह्मैव विचित्राकारेण परिणमते। तृतीयस्य मते कर्मफलानि च अनिष्टानि भुङ्क्ते, नियन्त्रंशस्य भोक्तृत्वं नास्ति। तत्र उच्यते कर्मफलानि च अनिष्टानि ब्रह्मैव भुङ्क्ते इत्युक्तम्। तत्र सः वदति भोः नियन्त्रंशः अन्यः, नियन्त्रंशस्य भोक्तृत्वं नास्ति, नियन्त्रंशस्य यत् सर्वज्ञत्वम् अस्ति
तत् भोक्तृंशस्य नास्ति। तत्र अंशत्रयम् शक्तित्रयम् अंशत्रयम् भोक्तृंशस्य नियंतृत्वं नास्ति, नियंत्रंशस्य भोक्तृत्वं नास्ति। नियंत्रंशस्य भोक्तृत्वं नास्ति, भोक्तृंशस्य नियंतृत्वं नास्ति। ज्ञातं वा? भोक्तृंशस्य नियंतृत्वं नास्ति, नियंत्रंशस्य भोक्तृत्वं नास्ति। तर्हि को दोषः इति चेत् नियंत्रंशः यः वर्तते सः सर्वज्ञः, सः भोक्तृंशः स्वस्माद् अभिन्नः इति जानाति चेत्, सर्वज्ञत्वात् जानाति चेत् स्वस्मिन् भोक्तृत्वम् अनुसन्दधात्येव स्वयमेव भुङ्क्ते। भोगो नाम अनुसन्धानमेव किल अन्ततो गत्वा। अस्माकं मते तथा नास्ति। स्थूल सूक्ष्म अवस्थ चेतनाचेतन वस्तु शरीरकं ब्रह्म कार्य कारण उभयावस्थावस्थितमिति वयं स्वीकुर्मः। तर्हि किं भवति? तत्तत् प्रकारगताः विकाराः अपुरुषार्थाश्च ब्रह्मस्वरूपे निरस्तनिखिलदोषगन्धत्वं सत्यसङ्कल्पत्वादि अपरिमित उदारगुणसागरत्वं च स्वीक्रियते। अत्रापि सागरम् इति प्रयोगः वर्तते। अपरिमित उदार गुणसागरम्, तत्र सागरशब्दः घञन्तशब्दः किल। सागरम् इति नपुंसकलिङ्गः कथं भवति चेत् बहुरीरेव कर्तव्यः। प्रकारभूत चेचिद्वस्तुगताः अपरुषार्थाः स्वरूप अन्यथाभावाश्च इति सर्वं समञ्जसम् इति स्थितिः। तत्र वेदः उत्पत्तिः उक्ता, अनन्तरं तेजोधिकरणे सर्वस्यापि ब्रह्मकार्यत्वमेव परम्परया कारणत्वं नास्ति इति तदभिध्यानादेव तल्लिङ्गात् सह बहुभवनविषयक अभिध्यानात् परमात्मलिङ्गात् निरूपितम्। तदनन्तरम् आत्मनः उत्पत्तिरस्ति वा वेदादिवत् इति पृष्टम्। नास्ति इत्युक्तम्। आत्मशब्देन जीवः उक्तः। इदानीं प्रसङ्गात् जीवस्वरूपनिरूपणं क्रियते, प्रासङ्गिकसङ्गतिः। तत्र त्रयः पक्षाः सन्ति। सौगताः कापिलाः च चिन्मात्रमेव आत्मनः स्वरूपमिति वदन्ति, चैतन्यस्वरूपम् आत्मनः स्वीकुर्वन्ति। कणादमतानुयायिनः पाषाणकल्पः आत्मा इति वदन्ति। तत्र आगन्तुकं चैतन्यं स्वीक्रियते। अयम् आत्मा चैतन्यस्वरूपः नास्ति कणादमते, परन्तु तत्र चैतन्यम् आगन्तुकं क्षणिकानि ज्ञानानि स्वीक्रियन्ते तेषां पक्षे। तद्वत् चैतन्यं नाम तत्र धर्माः सन्ति, ते तु जगतः अपरमार्थत्ववादिनः न सन्ति किल, प्रकृतिकारणत्ववादिनः। तत्र पारमार्थिकः अध्यासः स्वीक्रियते। अध्यासः नाम भ्रमः, आरोपः। आरोपेण चैतन्ये पारमार्थिकधर्मः स्वीक्रियते। तत्र अध्यासस्तु पारमार्थिकः किल।
अध्यासस्तु पारमार्थिक चैतन्ये बुद्धिधर्माः अध्यस्ताः सन्ति। बुद्धिधर्माः तत्र अपारमार्थिकाः चैतन्ये न सन्ति। बुद्धिधर्माः बुद्धावेव सन्ति। किन्तु बुद्धिधर्माणां तत्र आरोपस्तु सत्यः किल, आरोपः सत्यः स्वीक्रियते। अनन्तरं चैतन्यं तावत् विभुः इति स्वीक्रियते, आत्मा विभुः इति स्वीक्रियते, तत्र विभुत्वं स्वीक्रियते। तादृशधर्माणां विषये क्लेशः नास्ति। तत्र बुद्ध्यादयः अष्टौ गुणाः तत्र न स्वीक्रियन्ते। आलयविज्ञानादिकं परन्तु सौगतमतेपि चैतन्यस्य निर्धर्मकत्वं नास्ति। धर्मकत्वम् इत्येव वदन्ति। चैतन्य सौगतः इत्युक्तौ प्रसिद्धः कः? योगाचारः। सर्वेष्वपि योगाचारमतमेव प्रसिद्धं मतं। योगाचारस्तु साकार ज्ञानं स्वीकरोति किल, साकारः इति कथनेन एव तत्र किञ्चित् धर्मः कश्चित् अस्ति इति, परन्तु सच्च आकारः ज्ञानात् अतिरिच्यते वा न वा इति प्रश्नः भवति। ते तु भावरूपधर्मं न स्वीकुर्वन्ति। तत् तेषां पक्षः अद्वैतिपक्षः सदृशः तेषां, परन्तु अद्वैती तु नित्यं विज्ञानं स्वीकरोति, ते तु ज्ञानसन्ततिं स्वीकुर्वन्ति। अत्र भगवतः तृतीयः पक्षः वर्तते बादरायणस्य, ज्ञातृत्वमेव अस्य स्वरूपम् इति। ज्ञातृत्वमेव अस्य आत्मनः स्वरूपम्, नाम ज्ञानस्य चैतन्यस्य सतः आत्मनः ज्ञातृत्वं स्वरूपम् इत्युच्यते। तेषां पक्षे ज्ञातृत्वं न स्वीक्रियते। ज्ञातृत्वम् एव अस्य स्वरूपम् इत्यस्य श्रुतप्रकाशिका ज्ञातृत्वं स्वस्य परस्य च अवभास प्रतिसंबन्धित्वम्। अवभास प्रतिसंबन्धित्वं भासमानं वस्तु यस्मै भाति स हि ज्ञाता तथात्वं ज्ञातृत्वं अहंत्वमित्यर्थः इति। ज्ञातृत्वं स्वस्य परस्य च अवभास प्रतिसंबन्धित्वम् इति स्वारस्यमस्ति। ज्ञातृत्वमेवास्य स्वरूपमिति लिखति किल, तर्हि किं ज्ञानत्वं न स्वीक्रियते वा इति कश्चित् प्रश्नः भवति। तत् भाष्यकारस्य अत्र नेष्टं, तद्विषये विचारः नेष्टः। ज्ञानस्वरूपत्वं स्वीकृत्य एतदधिकरणे ज्ञातृत्वं स्थाप्यते, परन्तु श्रुतप्रकाशिकाचार्यः ज्ञातृत्वमेवास्य स्वरूपम् इति भाष्ये पङ्क्तेः यथाश्रुतार्थः पाषाणकल्पस्य आत्मनः आगन्तुकज्ञानयोगित्वं नास्ति, नित्यज्ञानयोगित्वमेव इति कथने भाष्यकारस्य तात्पर्यमिति कश्चित् मुह्येते इति मत्वा स्वस्य परस्य च अवभासप्रतिसम्बन्धित्वम् इत्युक्तम्। स्वस्य आत्मनः यः अवभासः तत्प्रतिसम्बन्धी स्वयमेव, स्वस्य अन्यः ज्ञाता नास्ति। स्वस्य अन्यः ज्ञाता नास्ति इत्युक्तौ स्वयमेव ज्ञानस्वरूपः। ज्ञातृत्वं स्वस्य परस्य च अवभासप्रतिसम्बन्धित्वं, स्वस्य परस्य च यः अवभासः, अवभासो नाम ज्ञानम्, अवभासो नाम भानं वा ज्ञानं वा, तत्प्रतिसम्बन्धित्वं तस्यैव वर्णनं कृतं। प्रतिसम्बन्धित्वं नाम फलित्वं, भासमानं वस्तु यस्मै भाति स हि ज्ञाता तथात्वं ज्ञातृत्वम् अहंत्वमित्यर्थः। स्वरूपं स्वाभाविक आकारः, स्वरूपं स्वस्य रूपं स्वरूपं
स्वस्य असाधारणं रूपम्। तत्र पूर्वपक्षी वदति चिन्मात्रमिति, मात्र च ज्ञातृतादिव्यावृत्तिः इति। ज्ञातृत्वव्यावृत्तिः क्रियते कुतः? तथा श्रुतेः आत्मा नोत्पद्यते इत्युक्तं किल, श्रुतेरेव मया तथा उच्यते। पूर्वपक्षी वदति अंतर्यामी ब्राह्मणे हि यहात्मतिष्ठन् इति माध्यन्दिरीयपर्यायस्य स्थाने यो विज्ञाने तिष्ठन् इति काण्वाधीयते। आत्मनि तिष्ठन् इति माध्यन्दिन शाखायां, काण्वशाखायां यो विज्ञाने तिष्ठन् इति पठितम्। पूर्वं तु काण्डशाखायां यो विज्ञाने तिष्ठन् इत्यस्ति, तत्स्थाने माध्यन्दिनशाखायां यात्मनि तिष्ठन् इति अस्ति इति बहुत्र उपादितमस्ति। इदानीं तु पूर्वपक्षी एवं वदति, आत्मनि तिष्ठन् इति स्थाने विज्ञाने तिष्ठन् इति ज्ञानवाची शब्दः प्रयुक्तः, अतः ज्ञानस्वरूपमेव तत्। एवमेव विज्ञाने यज्ञन्तनुते इत्यपि अधीयते। कर्तुरात्मनः विज्ञानमेव स्वरूपं श्रूयते। अत्र विज्ञानमेव स्वरूपं श्रूयते इत्यस्ति किल, अत्र स्वरूपमिति शब्दस्य स्वाभाविकाकारः इति व्याख्यानं निचये कृतमस्ति। स्वरूपं स्वाभाविकाकारः, विज्ञानमेव स्वाभाविकः आकारः। स्वस्य रूपं स्वरूपमित्येव, परन्तु स्वाभाविकः आकारः विज्ञानमेव। स्वाभाविकाकारः अत्र तु स्वरूपं स्वाभाविकाकारः इत्यस्ति किल, अत्र स्वरूपशब्दः श्रुतप्रकाशिकायां पूर्वतनस्वरूपशब्दः। ज्ञातृत्वमेवास्य स्वरूपम् इत्यत्र स्वरूपशब्दः। एतस्मिन् पक्षे स्वरूपशब्दः स्वस्य रूपम् इति व्याख्यातुं न शक्यते। स्वरूपं नाम स्वयमेव, स्वं रूपं, स्वाभिन्नं रूपम् इत्यर्थः। स्मृतिषु च ज्ञानस्वरूपम् अत्यन्तनिर्मलं परमार्थतः इत्यादिषु आत्मनः ज्ञानस्वरूपत्वं प्रतीयते। स्मृतिष्वपि ज्ञानस्वरूपम् अत्यन्तनिर्मलं परमार्थतः इत्यत्र आत्मनः ज्ञानस्वरूपत्वम् उक्तमस्ति। अपरस्तु काणादः एवं वदति, जीवात्मनः ज्ञानत्वं ज्ञातृत्वं यदुभयं स्वाभाविकं वक्तुं न शक्यते। तथा सति आत्मा सर्वगतः, तस्य सर्वदा सर्वत्र उपलब्धिः स्यात्। जीवात्मा ज्ञानस्वरूपः, ज्ञातृस्वरूपश्च, उभयं ज्ञातृत्वं ज्ञानत्वं च यदि स्वाभाविकं, तर्हि सर्वगतस्य आत्मनः सर्वत्र सर्वदा उपलब्धिः स्यात्। कथम्? आत्मा विभुः, ततो ज्ञानस्वरूपः। सः स्वाभाविक ज्ञातृत्वाश्रयः यदि भवति, तर्हि ज्ञातृत्वं तस्य स्वाभाविकम् इति कृत्वा सर्वदा ज्ञानाश्रयः भवति। तस्य विभुत्वात् सर्वत्र ज्ञानाश्रयः भवति। ज्ञानत्वं स्वीकृतम् इति हेतो अयं दोषः नास्ति। ज्ञातृत्वं स्वाभाविकम्, आत्मनः विभुत्वं च स्वीकृतं चेत् अयं दोषः तेन उक्तः। परन्तु ज्ञानत्वे ज्ञातृत्वे च स्वाभाविके इति पङ्क्तिरस्ति, तत्र ज्ञातृत्वे स्वाभाविके इति पक्षे एव इदं दोषः, इदम् आपादनं भवति। आत्मा नित्यः विभुश्च, तस्य ज्ञातृत्वम् इति स्वाभाविकं सर्वत्र सर्वदा उपलब्धिः स्यात्। करणानां च वैयर्थ्यात्,
ज्ञानस्तु तेन ज्ञानसम्बन्धी निषेधितुम् अथवा निषेधः करणीयः तेन नैयायिकेन किल परन्तु ज्ञानत्वनिषेधस्तु तेन न कृतः परन्तु ज्ञानत्वं ज्ञानत्वे ज्ञातृत्वे च स्वाभाविके अस्ति किल ज्ञातृत्वे स्वाभाविके एव अयं दोषः भवति ज्ञानत्वं स्वाभाविकं चेत् अयं दोषः न भवति अथवा एवं स्वीकुर्मः तृतीयदोषः सर्वत्र तस्य ज्ञातृत्वं स्यात् सर्वदा ज्ञातृत्वं स्यात् तस्य ज्ञानत्वं यदि स्वभावः तर्हि सर्वदा सर्वत्र तस्य उपलब्धिः स्यात् तस्यैव उपलब्धिः स्यात् तद्विषयक उपलब्धिः स्यात् तद्विषयक उपलब्धिः स्यात् इदं तु ज्ञानस्वरूपं किल आत्मा यदि ज्ञानस्वरूपः तर्हि आत्मा स्वप्रकाशः किल ज्ञानस्वरूपः इत्यस्य तु स्वप्रकाशः इत्यर्थः तर्हि आत्मनः स्वप्रकाशत्वे सर्वदा सर्वत्र तस्य स्वप्रकाशत्वाविशेषात् आत्मनः नाम कर्मणि षष्ठी आत्मविषयक उपलब्धिः स्यात् तस्य इत्यस्य तन्निष्ठ उपलब्धिः स्यादिति एकः अर्थः ज्ञानत्वपक्षे तद्विषयक उपलब्धिः स्यात् स्वप्रकाशत्वाविशेषात् किञ्च करणानाञ्च वैयस्य प्रसङ्गः सुषुप्तिमूर्च्छादिषु सतोऽपि आत्मनः चैतन्य अनुपलब्धेः जाग्रतः सामग्र्यां सत्यां ज्ञानोत्पत्तिदर्शनात् अस्य ज्ञानं न स्वरूपं वदति सुषुप्तिमूर्च्छादिषु आत्मा अस्ति चेदपि चैतन्यं न उपलभ्यते यदि आत्मनः चैतन्यं स्वरूपं स्यात् सुषुप्तिमूर्च्छादिषु चैतन्यस्य उपलब्धिः स्यात् आत्मा तु अस्ति किल आत्मा तु चैतन्यस्वरूपः जाग्रतदशायामपि सामग्री अस्ति चेदेव ज्ञानं जायते अन्यथा ज्ञानं तु न जायते अतः ज्ञानमस्य स्वरूपं नास्ति ज्ञायते वा सुषुप्तिमूर्च्छादिषु सतोऽपि आत्मनः चैतन्य अनुपलब्धे नाम आत्मा अस्ति चेदपि तस्य ज्ञानं नोपलभ्यते नाम आत्मविषयक चैतन्यं नोपलभ्यते इत्यर्थः जाग्रतदशायां सामग्री अस्ति चेदेव ज्ञानं जायते आत्मविषयक ज्ञानं जायते अतः आत्मा ज्ञानस्वरूपो नास्ति ज्ञानस्वरूपः नास्ति नापि ज्ञातृत्वं स्वाभाविकमिति वदामः वा चेत् आगन्तुकमेव चैतन्यं सर्वगतत्वं च आत्मनः अवश्याभ्युपेयं सर्वत्र कार्योपलब्धे यथा वदति नापि ज्ञातृत्वं आगन्तुकमेव चैतन्यम् इति चैतन्यमपि आगन्तुकमेव अस्य स्वीकर्तव्यम् सर्वगतत्वं च आत्मनः अवश्याभ्युपेत्यम् आत्मनः सर्वगतत्वम् अवश्यं स्वीकर्तव्यम् इति वदति आत्मनः सर्वगतत्वं कुतः स्वीकर्तव्यम् सर्वत्र कार्योपलब्धे इदानीम् अत्र वर्तमानः पुरुषः अस्य किञ्चित् कालानन्तरं तत्र देशान्तरे कार्यमुपलभ्यते तत्र आत्मा सर्वत्र सन्निहितः शरीरमेव गच्छति
आत्मनः गतिकल्पनायां किमपि प्रमाणं नास्ति। अत्र भाष्यं न ज्ञानं स्वरूपं नापि ज्ञातृत्वम् इत्यत्र नापि ज्ञातृत्वमपि स्वरूपं तदानीक एवमेव दोषः भवति इति अनुशङ्का कर्तव्या। चैतन्यम् आगन्तुकमेव स्वीकर्तव्यम् इति। श्रुतिरपि ज्ञानम् आगन्तुकमिति प्रदर्शयति। सुषुप्तिकाले ज्ञानाभावः श्रुत्या उच्यते। कथं नाह खलु अयम् एवं सम्प्रति आत्मानं जानाति अयमहमस्मीति नो एव इमानि भूतानि इति। तथा मोक्षदशायां ज्ञानाभावं दर्शयति। न प्रेत्य संज्ञा अस्ति। प्रेत्य मोक्षकाले संज्ञा ज्ञानं नास्ति, एकीकृत्य ज्ञानं नास्ति, देहात्मैक्य ज्ञानं नास्ति इत्यर्थः, संसारो नास्ति इत्यर्थः। सिद्धान्ते अनेन उच्यते न प्रेत्य संज्ञा अस्ति, प्रेत्य मोक्षकाले संज्ञा ज्ञानं नास्ति इति तार्किकेण उच्यते। तर्हि ज्ञानस्वरूपम् अत्यन्तनिर्मलम् इत्यादि प्रयोगः वर्तते किल। इति चेत् ज्ञानं तावत् आत्मनः असाधारणगुणः, ज्ञानाधिकरणमात्मा इति किल लक्षयन्ति ते। असाधारणगुणः इति कृत्वा असाधारणगुणत्वेन लाक्षणिकः ज्ञानशब्दः। एवं प्राप्ते प्रत्यक्षे ज्ञोत एव ज्ञ एव अत्र ज्ञोत एव इति अतः श्रुतेः, अत एव श्रुतेः। पूर्वं नात्मा श्रुतेः इत्यत्र श्रुतेः इत्यस्ति किल, तच्छ्रुतेः इत्यत्र अनुवर्तिः। अत एव अश्रुतेः इति छेदकृतः किल कैश्चित्, तत्रापि अनुपत्तिर्वर्तते। अश्रुतेः तत्र उच्यते चेत् श्रुतेः इति तत्र अनुवृत्तिः अत्र कथं वक्तुं शक्यते। अत एव इत्यनेन सर्वनामशब्देन पूर्वोक्त अश्रुतेः इत्यस्य अनुवादः किल कर्तुं शक्यते, परामर्शः किल कर्तुं शक्यते। अत एव श्रुतेरेव ज्ञ एव, अत एव श्रुतेरेव न अतः ज्ञ एव इति अन्वयः। अतः श्रुतेः ज्ञ एव। अत्रापि मया एवम् उच्यते, ज्ञ एव इत्यनेन अन्ययोगव्यवच्छेदः नोच्यते, अन्ययोगव्यवच्छेदः नोच्यते, ज्ञातृत्वायोगव्यवच्छेदः उच्यते। ज्ञ एव ज्ञातृत्वं नास्ति, सर्वदा ज्ञातृत्वायोगव्यवच्छेदः कृतः। ज्ञातृत्वं स्वाभाविकज्ञातृत्वाश्रयः इति एवकारेण उच्यते, अयोगव्यवच्छेदः क्रियते। ज्ञ एव इत्यनेन जडभिन्नः इत्युच्यते। जडभिन्नः इत्युक्तौ तर्हि कपिलमतस्य वारणं कथं भवति। नास्ति, ज्ञोत एव इत्युक्तौ ज्ञातृत्वाश्रयः एव, ज्ञातृत्वाश्रयः एव इत्यर्थः। अज्ञातृभिन्नः इति किल अर्थः भवेत्, अज्ञातृभिन्नः इति किल अर्थः भवेत्। अज्ञातृभिन्नः इति अर्थः इति भवति, तर्हि सांख्यमतव्यावृत्तिर्भवेत्, तर्हि तार्किकमतव्यावृत्तिः कथं भवति। तदपेक्षया ज्ञातृत्वायोगव्यवच्छेदः इति उच्यते, तर्हि तार्किकमतव्यावृत्तिः भवति, तार्किकमतव्यावृत्तिर्भवति। तेन कपिलमतव्यावृत्तिर्भवति चेत् तेन ज्ञातृत्वमेव नोच्यते।
ज्ञेय एव इत्युक्तम्। उभयत्र अस्ति, ज्ञेय एव अत एव अस्ति। ज्ञेय एव इत्युक्तं भो, अतः उभयत्र अत एव इत्यस्ति वा? अत एव श्रुतेरेव इत्यर्थः इति वा? एकत्र एव अन्वयः कर्तुं शक्यते। तत्र उभयत्र अन्वयः न भवितुमर्हति। ज्ञेय एव अयमात्मा एवकारः प्रथमतः ज्ञः इत्यत्र योजितः किल, तत्रैव योजनं कर्तव्यं। किमर्थम् आवृत्तिः कार्यः? श्रुतित एव इति आर्थिकम्। नात्मा श्रुतेरिति प्रकृता श्रुतिः अतः शब्देन परामृश्यते। तथा छान्दोग्ये प्रजापतिवाक्ये मुक्तामुक्तात्मस्वरूपकथने अथ यो वेद इदं जिघ्राणीति सा आत्मा। इदं ज्ञायते खलु। मुक्तामुक्तस्वरूपकथने प्रजापतिविद्यायां प्रजापतिवाक्ये अनन्तरम् अथ यो वेद इदं जिघ्राणीति सा आत्मा। मनसैव एतान् कामान् पश्यन् रमते एते ब्रह्मलोके सत्यकामसत्यसङ्कल्पः। सर्वत्रापि ज्ञानाश्रयः एव आत्मा इत्युच्यते। नोपजनं स्मरन् इदं शरीरम्। एतेषु स्थलेषु सर्वत्र पश्यतु, एतेषु सर्वेष्वपि स्थलेषु आत्मा ज्ञानाश्रयः इत्येव उच्यते। अन्यत्रापि न पश्यो मृत्युं पश्यति। इदं तावत् भूमविद्यायां वर्तते। एकधा भवति त्रिधा भवति इत्यत्र प्रकरणे भूमविद्यायां न पश्यो मृत्युं पश्यति इति। तथा वाजसने एके कत आत्मा इति पृष्ट्वा योऽयं विज्ञानमयः प्राणेषु हृदि अन्तर्ज्योतिः पुरुषः इति विज्ञानमयः इति उच्यते। तत्र तु किं भवति, विज्ञानस्वरूपस्य सतः तस्य विज्ञानाश्रयत्वम् उक्तम्। हृदि अन्तर्ज्योतिः पुरुषः प्राणेषु हृदय। तत्र कथम् अन्वयः उक्तः, प्राणेषु हृदि अन्तर्ज्योतिः। प्राणेषु इत्यनेन प्राणयुक्तः इत्यर्थः, अथवा प्राणयुक्ते हृदि, प्राणयुक्तहृदि विज्ञानमयः अन्तर्ज्योतिः पुरुषः इत्यर्थः। तथा प्राणेषु हृदि हृदयं वर्तते वा? प्राणशब्दस्य इन्द्रियाणि मुख्यप्राणश्च अर्थः। तथा विज्ञातारमरे केन विजानीयात् जानात्येवायं पुरुषः एष हि द्रष्टा श्रोता घ्राता रसयिता मन्ता बोद्धा कर्ता विज्ञानात्मा पुरुषः। तत्रापि पश्यतु, विज्ञानात्मा पुरुषः कर्ता कृत्याश्रयः, बोद्धा सामान्यतः ज्ञानाश्रयः, मन्ता मननाश्रयः, मनोजन्य ज्ञानाश्रयः, रसयिता घ्राता श्रोता दृष्टा इत्युक्तम्। एवमेवास्य परिद्रष्टुः इमा षोडशकलाकर परिद्रष्टा इति द्रष्टुशब्दः वर्तते। अनेन ज्ञोत एव इति अस्माकं सिद्धान्ते सूत्रम् अत्यन्तं स्वारस्यकम्। ज्ञः इति सूत्रमस्ति किल, ज्ञः इति सूत्रं तत्र ज्ञः इति पाणिनिसूत्रे युगुबध ज्ञाप्रीकरः इत्यनेन कप् प्रत्ययः भवति। कप् प्रत्यये इति जानाति इति ज्ञानाश्रयः एव ज्ञः इत्यस्य अर्थः। अतः ज्ञः इत्यस्य ज्ञानस्वरूपम् इति अर्थवर्णनं परमते कर्तव्यं भवेत्, तदयुक्तम्। एवं शब्दव्युत्पत्ति अनुसारेण ज्ञानाश्रयत्वं लभ्यते। ज्ञानस्वरूपत्वं तु अग्रे वक्ष्यति, स्वयं सूत्रकारः वक्ष्यति, भाष्यकारो प्रतिपादयिष्यति। परन्तु ज्ञः इत्यत्र चैतन्यमात्र स्वरूपत्वं तु सूत्रकारेणैव निराकृतमस्ति। तेन अद्वैतमतमपि निराकृतम्। अनेन सूत्रेण ज्ञानाश्रयत्वं सिद्ध्यति तावदेव।
ज्ञानस्वरूपत्वम् अनेन सूत्रेण न सिद्ध्यति सूत्रद्वये तत् प्रदर्शितमिति वदेयुः चतुर्थाध्याये एकं सूत्रमस्ति अत्र एकं सूत्रम् आगमिष्यति यत्तुक्तं ज्ञातृत्वे स्वाभाविके सति सर्वगतस्य तस्य सर्वदा सर्वत्र उपलब्धिः प्रसज्यते इति ज्ञातृत्वं स्वाभाविकं चेत् अत्र पश्यतु ज्ञानत्वे ज्ञातृत्वे च इति अत्र उक्तं किल अत्र किं वदति ज्ञातृत्वे स्वाभाविके सति सर्वगतस्य तस्य सर्वदा सर्वत्र उपलब्धिः प्रसज्यते इति तत्रोच्यते उत्क्रान्तिगत्यागतीनाम् ज्ञातृत्वं स्वाभाविकं चेत् सर्वगतस्य तस्य सर्वदा सर्वत्र उपलब्धिः प्रसज्यते इति काणालेन उक्तं किल तत्र वदति उत्क्रान्तिगत्यागतीनाम् अयं न सर्वगतः अयं न सर्वगतः आत्मा अणुरेव अयम् आत्मा उत्क्रान्तिगत्यागतीनां श्रुतेः अत्रापि श्रुतेः इति अनुवर्तते उत्क्रान्तिगत्यागतीनां श्रुतेः इति उत्क्रान्तिस्तावत् श्रूयते तेन प्रद्योतेन एष आत्मा निष्क्रामति चक्षुषो वा मूर्ध्नो वा अन्येभ्यो वा शरीरदेशेभ्यः इति तत्र ज्ञोत एव इत्यत्र अतः श्रुतेः इति अस्माभिरुच्यते इतरैः अतः इत्यनेन ताभ्यः श्रुतिभ्यः इति उच्यते अश्रुतेः इत्यस्य अनुवृत्तिः कर्तुं न शक्यते किल अतः ताभ्यः इत्युच्यते तद्युक्तमेव परन्तु ताभ्यः इति तावत् उत्क्रान्तिगत्यागतीनाम् इत्यत्र न सम्भवति उत्क्रान्तिगत्यागतीनां ताभ्यः उत्क्रान्तिगत्यागतीनां श्रुतिभ्यः इति वक्तव्यम् किल उत्क्रान्तिगत्यागतीनां श्रुतिभ्यः इति वक्तव्यम् तत्र श्रुतेः इत्येव कथने किञ्चित् औचित्यं वर्तते यतः उत्क्रान्तेः एका श्रुतिः गतेः एका श्रुतिः आगतेः अपरा श्रुतिः तत्र एकैका श्रुतिः भवति चेत् श्रुतिभ्यः इति कथं वक्तुं शक्यते इति पूर्वम् अनुवृत्तिः नास्ति अतः इति परामर्शशब्देन उक्तं तर्हि अत्र कथम् अनुवृत्तिः तथा समीचीनं पूर्वम् अतः इत्यनेन श्रुतिभ्यः इति परामृष्टं वर्तते उत्क्रान्तिगत्यागतीनाम् इत्यत्र अतः इति तु नास्ति सूत्रे अतः इति नास्ति अतः किं कर्तव्यम् अध्याहारः कर्तव्यः श्रुतेः इति अध्याहारः कर्तव्यः श्रुतेः इति अध्याहारः कर्तव्यः श्रुतेः अन्यः विषयः त्यज्यतां मया उक्तः अन्यः विषयः त्यज्यताम् अत्र इतरैः एवम् उच्यते अतः इत्यत्र ताभ्यः इति नात्वा श्रुतेः नित्यत्वाच्च ताभ्यः इत्युक्तं किल श्रुतिभ्यः इत्यर्थे ताभ्यः इत्युक्तं ताभ्यः इत्येव पुनः अतः इत्यनेन परामृश्यते इति तैः उक्तमस्ति सः एकः विषयः भवद्भिः अत्र ज्ञातव्यः अन्यः विषयः त्यक्तव्यः ताभ्यः इत्यत्र सर्वनामशब्देन तस्यै परामर्शः वक्तव्यः सिद्धान्ते पूर्वोक्तश्रुतेः परामर्शः अस्ति इति वक्तुं शक्यते ताभ्यः श्रुतिभ्यः नित्यत्वम् तद् अतः इत्यनेन पूर्वपक्षमध्ये ताभ्यः इत्यत्र तस्य परामर्शः सर्वनामशब्देन पूर्वपक्षी मते ताभ्यः इति कुतः अस्ति ताभ्यः पूर्वपक्षी मते मया नोच्यते इतरेषां व्याख्याने अतः इत्यनेन ताभ्यः इति यदुक्तं तदेव उच्यते अतः इत्यत्र तु विभक्तिक्लेशः नास्ति किल अव्ययं किल तत् ताभ्यः इत्यत्र तच्छब्देन कस्य परामर्शः श्रुतीनां परामर्शः तत्तु सिद्धान्तिनां वक्तुं शक्यते श्रुतीनां परामर्शः
आत्मा नोत्पद्यते अश्रुतेः नित्यत्वाच्च ताभ्यः इत्यत्र एक एव किल अर्थः मतद्वयेपि श्रुतिभ्यः इति किल अर्थः। अस्तु गतिरपि उच्यते एवैके च अस्मान् लोकात् प्रयन्ति चन्द्रमसमेव ते गच्छन्ति इति आगतिरपि श्रूयते तस्मात् लोकात् पुनरेति अस्मै लोकाय कर्मणे अस्मै लोकाय पुनः येति पुनः आयाति कुतः किमर्थम् आयाति कर्मणे लोकाय कर्मणे इत्यस्ति अस्य कर्म अस्ति किल कर्मफलम् अनुभोक्तुम् विभुत्वे हि एताः उत्क्रान्त्यादयः नोपद्येरन् अत्र नियोत एव इति एकम् अधिकरणम् उत्क्रान्तिगत्यागतीनाम् इति पृथक् अधिकरणं परे वदेयुः। अस्माकं सिद्धान्ते अस्मिन्नेव अधिकरणे ज्ञातृत्वं स्वाभाविकाकारः उच्यते तथैव अणुत्वमपि आत्मनः स्वरूपमित्युच्यते। स्वात्मना च उत्तरयोः इति च शब्दः अवधारणे उत्तरयोः यद्यपि उत्क्रान्तिः शरीरवियोगरूपत्वेन वक्तुं शक्यते। उत्क्रान्तिः नाम शरीरवियोगः इति कथञ्चित् स्थिरस्य नाम अचरस्य आत्मनः वक्तुं शक्यते परन्तु गत्यागति तावत् अणुत्वेनैव सम्पाद्ये स्वात्मनैव सम्पाद्ये शरीरेण उत्क्रान्तिः कथञ्चित् सम्पादयितुं शक्यते गत्यागति तु स्वेनैव सम्पाद्ये नाणुः अतच्छ्रुतेः उत्क्रान्तिः शरीरेण भवितुमर्हति परन्तु गतिः आत्मनिष्ठमेव गतिः नाम उत्तरदेशसंयोगः किल उत्क्रान्तिर्नाम तस्य उत् नाम ऊर्ध्वं क्रान्तिः क्रमणम् ऊर्ध्वं क्रमणम् उत्क्रान्तिः तस्य शरीरवियोगः जातः इत्यर्थे कथञ्चित् उत्क्रान्तिः वक्तुं शक्यते। गतिः इत्युक्तौ उत्तरदेशसंयोगः विभोः आत्मनः उत्तरदेशसंयोगः कथं भवितुमर्हति तत्र वदति उत्क्रमणं हि अपसर्पणे इव मरणेऽपि रूढम् एवं भावप्रकाशिकायां स्पष्टतया उक्तम् उत्क्रमणं हि अपसर्पणे इव मरणेऽपि रूढम् तच्च अचलतोऽपि सतः कर्मक्षये देहस्वाम्य निवृत्य उपपद्यते गत्यागत्योः चरणे निरूढयोः कर्तृस्वभावरूपत्वात् इति भावः इदमेव समाधानम्। उत्क्रान्तिः मरणे रूढं वर्तते मरणे रूढा वर्तते अतः कथञ्चित् उत्क्रान्तिः स्थितस्य वक्तुं शक्यते। मरणं नाम देहयोगः इति गत्यागति तावत् पारिभाषिकतया वक्तुं न शक्यते। न अणुः अतच्छ्रुतेः इति चेन्न इतराधिकारात् आत्मा अणुः न भवति। अतच्छ्रुतेः योऽयं विज्ञानमयः प्राणेषु इति जीवं प्रस्तुत्य स वा एषः महान् अच आत्मा इति महत्त्वश्रुतेः अतच्छ्रुतेः इत्यस्ति। अतच्छ्रुतेः इत्यत्र न सः अतत् न सः न तत् अतत् अततः श्रुतिः अतच्छ्रुतिः अर्थावयेदव्यं नाम तच्छ्रुत्यभावः इति वदिष्यति। अत्र तु किं भवति महत्त्वश्रुतेः इति व्याख्यानं महत्त्वश्रुतेः इति व्याख्यानं महत्त्वम् अतत् शब्देन गृह्यते अतत् नाम तद्भिन्नम् अणुत्वभिन्नं श्रूयते चेत् इतराधिकारात् इतरशब्देन अत्र जीवः नोच्यते प्राज्ञः उच्यते
इतरशब्देन जीवः नोच्यते इतरस्य जीवादितरस्य प्राज्ञस्य तत्र अधिकारात् यद्यपि उपक्रमे जीवः प्रस्तुतः तथापि यस्यानविद्धः प्रतिबुद्ध आत्मा इति मध्ये परः प्रतिपाद्यते प्रतिबुद्ध आत्मा नाम प्राज्ञः आत्मा यस्य अनुविद्धः उपास्यः इत्यर्थः विदज्ञाने धातु यस्य उपास्यः प्रतिबुद्ध आत्मा प्राज्ञः आत्मा इति मध्ये परः प्रतिपाद्यते इति तत्संबंधी इदं वाक्यम् इतरस्य अधिकारः प्रस्तावः इतरप्रस्तावः मध्ये जातः इतरप्रक्रमः वर्तते स्वशब्द उन्मानाभ्याच्च साक्षात् अणुशब्दः एव वर्तते स्वशब्दः नाम स्ववाचकशब्दः स्वशब्दः एषोऽनुरात्मा चेतसा वेदितव्यः यस्मिन् प्राणः पञ्चधा सन्निवेश तत्र एषः अणुः आत्मा चेतसा वेदितव्यः इति चेतसा वेदितव्यः इति अणुः इति स्वशब्दः वर्तते उन्मानमपि वर्तते उद्धृत्यमानम् अणुसदृशं किञ्चित् वस्तु उद्धृत्य मानं परिमाणप्रदर्शनं वर्तते तन्मानत्वं जीवस्य श्रूयते परिमाणप्रदर्शनं बालाग्रशतभागस्य शतधा कल्पितस्य च भागो जीवः सविज्ञेयः आराग्रमात्रो हि अवरोऽपि दृष्टः इति च बालाग्रशतभागस्य नाम व्रीहिः वर्तते किल व्रीहेः उपरि व्रीहिः किं भवति व्रीहेः वृक्षः न भवति तृणाग्रं तस्य तृणाग्रेपि तत्र कश्चित् भागः वर्तते नुनि इति नेल् वाल् नुनि इत्यपि शब्दः वर्तते बालाग्रशतभागस्य शतधा कल्पितस्य शतभागस्य शतधा कल्पनं तत्र एकः भागः जीव परिमाणं वर्तते आराग्रमात्रो हि अवरोऽपि दृष्टः आराग्रं नाम आरम् इत्यनेनापि यदे उच्यते आरम् इत्यनेन आरम् इत्यनेन सूची भवति किल भिन्नमय आराग्रमात्रो हि अवरोऽपि दृष्टः अतः अणुत्वं सिद्धम् आत्मनः अणुत्वे सकलशरीरव्यापिनी वेदना कथं भवति आत्मा अणुः सकलशरीरव्यापिनी वेदना सकलशरीरव्यापी ज्ञानं कथं भवति चेत् अतः मतान्तरेण परिहारमाः मतान्तरम् अविरोधः चन्दनवत् इति हरिचन्दनबिन्दुः हरिचन्दनं नाम इदमेव चन्दनं हरिचन्दनबिन्दुः देहैकदेशवर्ती अपि सकलदेहव्यापिनम् आह्लादं जनयति तद्वत् आत्मा अपि देहैकदेशवर्ती अणुः देहैकदेशवर्ती चेदपि सकलदेशवर्तिनीं वेदनाम् अनुभवति सकलदेशवर्तिनीं वेदनां प्राप्नोति इत्यर्थः अनुभवति नाम वेदनां प्राप्नोति ओदनपाकं पचति इतिवत् इत्युक्तम् अथवा वेदनाशब्दस्य दुःखम् इत्यर्थः इति लिखितम् अत्र मतान्तरानुसारेण इत्युक्तं मतान्तरेण परिहारमाह इति कुतः मतान्तरमिदं भवति एकदेशे आत्मा वर्तते चेदपि सकलदेशवर्तिनीं वेदनां प्राप्नोति इति एकं समाधानम् उक्तम् इदं तु समतं नास्ति कुतः समतं नास्ति अग्रे भविष्यति अवस्थितिवैशेष्यात् इति चेत् न अभ्योगमात् सति
हरिचंदन बिंदु देह देश विशेषावस्थिति विशेषा तथा करोति। हरिचंदन बिंदु देह देश विशेषे वर्तते चेत् तस्य तु सकलदेश व्यापिनी व्यापिनीं वेदनां प्रति जनकत्वमस्ति। तत्र तद्वत् हरिचन्दनबिन्दो यथा भवति हरिचन्दनबिन्दु तद्वत् आत्मनः तथा नास्ति किल इति चेत् स्वारस्यं हरिचन्दनबिन्दुः यत्र कुत्रापि एकस्मिन् देशे विशेषे तद् एकदेशे देशविशेषे हरिचन्दनबिन्दोः स्थितिः अपेक्षिता। सर्वत्र हरिचन्दनबिन्दुः स्थाप्यते चेत् सर्वदेशव्यापिनी वेदना न भवति। भवति वा? पादे भवति वा? पादे चेदपि भवति वा? अग्रे शिरसि भवति चेदपि भवति वा? हृदये भवति चेत् सर्वत्र भवति। सर्वत्र तथा भवितुमर्हति वा? परन्तु अत्र देहदेश विशेष अवस्थिति विशेषादि पंक्तिरस्ति। सर्वत्र देशे हरिचंदन बिंदुः स्थाप्यते चेत् सर्वदेश व्यापिनी वेदना न भवति। तत्र भेदः वर्तते। चन्दनं तु हृदये वक्षस्थले किल स्थापयन्ति। सर्वत्र स्थाप्यते चेत् तत्र तथा न भवति। अन्यत्र स्थाप्यते चेत् न भवति, तथा न भवति चेत् आत्मनः तथा न भवति किल इति चेत् आत्मनापि देशविशेषे देहदेशविशेषे स्थितिः स्वीक्रियते अभ्युपगमात्। आत्मविषयेपि एवं देशविशेषे स्थितेः अभ्युपगमात्। कुत्र हृदि हि आत्मा वर्तते। हृदयदेशे हि आत्मस्थितिः श्रूयते। हृदि ह्ययम् आत्मा तत्र एकशतं नाडीनामिति। तथा कथम आत्मा इति प्रकृत्य योऽयं विज्ञानमय प्राणेषु हृदि अन्तर्ज्योतिः पुरुषः इति। अत्र व्याख्यानं कृतमस्ति न तु छन्दनस्य देशविशेषापेक्षा। अत्र अस्माकं प्रश्नस्य समाधानम् आगतम्। आत्मनः देशविशेषस्थितिख्यापनाय चन्दनदृष्टान्तः प्रदर्शितः न तु छन्दनस्य देशविशेषापेक्षा इति। चन्दनस्य देशविशेषापेक्षा नाम हृदये स्थाप्यते चेत् वक्षस्थले स्थाप्यते सत्यं। वक्षस्थले स्थाप्यते चेत् आनन्दः भवत्येव। परन्तु यत्र कुत्रापि चन्दनं स्थाप्यते चेदपि देहव्यापिनी वेदना काचित् भवति किल। परन्तु भेदः स्यात् आनन्दे भेदः कश्चित् स्यात्। तत्र लिखति हरिचन्दनस्य हृत् नासिका नयन श्रोत्रादि मनोप्रदेशेषु स्थित्या कार्यकरत्वम् न तु हृन्मात्रे इत्यभिप्रायेण न तु चन्दनस्य इत्युक्तम् इति। आत्मनः देशविशेषस्थितिख्यापनाय चन्दनदृष्टान्तः प्रदर्शितः न तु चन्दनस्य देशविशेषापेक्षा। तत्र अविरोधश्चन्दनवती इति तत्र धर्मभूतज्ञानस्य विषये किमपि नोक्तम्। अतः मतान्तरेण इत्युक्तम्। यत्र कुत्रापि आत्मा वर्तते चेदपि सकलदेहव्यापिनी वेदना भवति इत्यत्र दृष्टान्तः प्रदर्शितः। इदानीं स्वसिद्धान्तं वदति एकदेशवर्तिनः सकलदेहव्यापी कार्यकरत्व प्रकारं समतेन आह गुणाद्वा आलोकवत् इति। वा शब्दः मतान्तरव्यावृत्त्यर्थः। मतान्तरव्यावृत्त्यर्थं वा शब्दः वर्तते। गुणाद्वा आलोक। आत्मा स्वगुणेन ज्ञानेन सकलदेहं व्याप्य स्थितः धनोपूतज्ञानद्वारा आलोकवत् गुणात् स्वगुणात् ज्ञानात् सकलदेहं व्याप्य स्थितः आलोकवत्। यथा मणिद्युमणि प्रभृतीनाम् एकदेशवर्तीनाम् आलोकः अनेकदेशव्यापी दृश्यते।
मणिद्युमणिप्रभृतीनाम् एकदेशवर्तिनाम् आलोकः अनेकदेशव्यापी दृश्यते तद्वत् हृदयस्थस्य आत्मनः ज्ञानं सकलदेहं व्याप्य वर्तते। ज्ञाता प्रभास्थानी ज्ञाता दीपस्थानीयः प्रभास्थानीयं ज्ञानं तस्य स्वाश्रयात् अन्यत्र वृत्तिः मणिप्रभावद उपपद्यते इति प्रथमसूत्रे स्थापितम्। स्वाश्रयात् अन्यत्र कथं तिष्ठति ज्ञानम् इति चेत् प्रभा कथं तिष्ठति? ज्ञानस्य स्वाश्रयात् अन्यत्र वृत्तिः मणिप्रभावद उपपद्यते इति प्रथमसूत्रे स्थापितम्। न प्रभा तथा तिष्ठति तत्र प्रत्यक्षं प्रमाणमस्ति उपलब्धिः अस्ति चेत् अस्माकं प्रमाणमस्ति शास्त्रमस्ति प्रज्ञा च तस्मात् प्रसृता पुराणी इति। गुणात् सुगुणेन ज्ञानेन सकलदेवं व्याप्य अवस्थितः आत्मा इत्यन्वयः। तर्हि मणिवत् अथवा दीपवत् इति वक्तव्यं किल? आलोकवत् इति। आलोकवत् इति ज्ञानस्य विषये उक्तमस्ति। आलोकेन इव इत्यर्थः। परन्तु भाष्यकारेण आलोकः इव इति व्याख्यातम्। यथा आलोकः अनेकदेशव्यापी दृश्यते तद्वत् आत्मनः ज्ञानं व्यापी दृश्यते इति व्यापी वर्तते इत्येव लिखितमस्ति। पञ्चम्यास्तु अविरोध इत्यत्र गुणाद्वा आत्मा सगुणेन ज्ञानेन गुणाद्वा गुणाद्वा समीचीनं गुणाद्वा अविरोधः गुणाद्वा अविरोधः गुणसमीचीनं गुणाद्वा अविरोधः। व्यतिरेको गन्धवत् तथा च दर्शयति इति अस्ति। ननु उक्तं ज्ञानमात्रमेव आत्मा आत्मा ज्ञानस्वरूपमेव इत्युक्तं तर्हि ज्ञानस्य कथम् आत्मस्वरूपव्यतिरिक्तगुणत्वम् उच्यते इति चेत् व्यतिरेको गन्धवत् तथा च दर्शयति। एतानि सूत्राणि न्यायाधिकरणे अस्माकं सिद्धान्तस्य अत्यन्तं मुख्यानि। यतः प्रमेयम् अस्माभिः सर्वदा स्मर्येत, बहुवारं पठनेन प्रमेयं स्मर्येत। तदर्थसूत्राणि कुत्र सन्ति? व्यतिरेको गन्धवत् ज्ञानमात्रमेव आत्मा इत्युक्तं ज्ञानं तावत् स्वरूपव्यतिरिक्तगुणः इति कथम् उच्यते? ज्ञानम् आत्मा इत्युक्तम्। इदानीं ज्ञानम् आत्मव्यतिरिक्तः गुणः इत्युच्यते कथम् इति चेत् पृथिव्याः गन्धस्य गुणत्वेन उपलभ्यमानस्य ततो व्यतिरेकः गन्धवत् पृथिव्याः गन्धस्य गुणत्वेन उपलभ्यमानस्य ततो व्यतिरेकः पृथिवीता व्यतिरेकः। तथा जानामीति ज्ञातुर्गुणत्वेन प्रतीयमानस्य ज्ञानस्य आत्मनो व्यतिरेकसिद्धः। जानात्येवायं पुरुषः नाम व्यतिरेकः गन्धवत् ज्ञानस्य आत्मस्वरूपात् व्यतिरेकः गन्धवत् भवति। तथा च श्रुतिः दर्शयति जानात्येवायं पुरुषः। पृथक् उपदेशात् स्वशब्देनैव व्यतिरेक उपदेशः वर्तते। विज्ञानं विज्ञातुः पृथक् उपदिश्यते पृथक् उपदिश्यते। पृथक् उपदेशात् नाम पृथक्त्व उपदेशादित्यर्थः, पृथक्त्वस्य उपदेशादित्यर्थः। परन्तु पृथक् उपदिश्यते इति भाष्यं सूत्रार्थवर्णनकाले पृथक्त्वस्य उपदेशात् न हि विज्ञातुर्विज्ञातेः विपरिलोभो विद्यते। विज्ञातुः इति षष्ठ्या अन्यत्वम् अवेदी। षष्ठ्यान्यत्वम् अवेदी इत्युक्ते आनन्दमयाधिकरणं। षष्ठ्या अन्यत्वं तावत् अत्र ज्ञातं वर्तते। इतः परं तत्र यो विज्ञाने तिष्ठन् विज्ञाने यज्ञं तनुते ज्ञानस्वरूपम् अत्यन्तनिर्मलं परमात्मा इत्यादौ
ज्ञानमेव आत्मा इति व्यपदिश्यते किल तर्हि भवता आत्मनः ज्ञानं धर्मः इत्युच्यते कथम् इति चेत् तद्गुणसारत्वात् तु तद्व्यपदेशः प्राज्ञवत् तु शब्दः चोद्यं व्यावर्तयति तद्गुणसारत्वात् तद्गुणः विज्ञानगुण तद्गुणसारत्वात् विज्ञानगुणसारत्वात् आत्मनः विज्ञानमिति व्यपदेशः तत्र विज्ञानगुणप्रधानत्वात् तद्गुणसारत्वात् स च गुणः तद्गुणः स च गुणः तद्गुणः स चासौ गुणश्च तद्गुणः तद्गुणः सारः यस्य सः तद्गुणसारः आत्मनः तद्गुणप्रधानकत्वात् सारो नाम प्रधान तद्व्यपदेशः विज्ञानशब्देन व्यपदेशः प्राज्ञवत् प्राज्ञस्य आनन्दः सारभूतः गुणः इति कृत्वा आनन्दशब्देन व्यपदेशः यथा भवति यदेष आकाश आनन्दो न स्यात् आनन्दो ब्रह्मेति व्यजानात् प्राज्ञस्य आनन्दः सारभूतो गुणः स एको ब्रह्मण आनन्दः आनन्दं ब्रह्मणो विद्वान् नैभेति कुतश्च नेति यथा वा सत्यं ज्ञानमनन्तं ब्रह्मेति उपस्थितः प्राज्ञस्य ज्ञानशब्देन व्यपदेशः अत्र स्वारस्यमस्ति ब्रह्मणः आनन्दः सारभूतो गुणः अतः ब्रह्म प्राज्ञः परमात्मा आनन्दशब्देन उच्यते सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र ज्ञानशब्देन परमात्मा उच्यते सः ब्रह्मणा उपस्थितः यस्सर्वज्ञ इत्यादिषु प्राज्ञस्य ज्ञानं सारभूतो गुण इति विज्ञायते तत्र ज्ञानवत्वं ज्ञायते उपस्थितः सर्वज्ञः इत्यादौ ज्ञानं सारभूतः गुणः इति ज्ञायते एतत् ज्ञानेन किल व्यपदेशः कृतः अतः सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र ज्ञानशब्देनैव परमात्मा कथितः वर्तते अतः त्रीणि उदाहरणानि प्राज्ञस्य विषये आनन्दशब्दः एकः अनन्तरं ज्ञानशब्दः अपरः जीवविषये ज्ञानशब्दः ज्ञानवाची शब्दः इत्यादौ ज्ञानाश्रयः ज्ञानवाची शब्दः जीवं वदति ज्ञानस्य जीवं प्रति सारभूतगुणत्वात् यस्य यः सारभूतः गुणः तेन शब्देन तद्वाचकशब्देन सः उच्यते इति स्थितिः यावदात्मभावित्वाच्च न दोषस्तद्दर्शनात् अत्रैव चकारेण स्वयं प्रकाशितम् उच्यते आत्मनः ज्ञानस्वरूपत्वम् अस्मिन् सूत्रे सूत्रकारेण उच्यते विज्ञानस्य यावदात्मभावि धर्मत्वं नाम आश्रयसत्ता समनेतसत्ताकत्वम् आश्रयसत्ता समनेतसत्ताकत्वम् यावदात्मभावि धर्मत्वात् वस्तुतः समनेतत्वं तु न लभ्यते यावत् शब्दस्तु व्यापकत्वार्थः यावदात्मभावी धर्मत्वं नाम आत्मसमसत्ताकत्वम् आत्मसत्ता समनेतसत्ताकत्वम् विज्ञानस्य यावदात्मभावी धर्मत्वात् तेन तद्व्यपदेशः न दोषः तेन आत्मवाचि शब्देन तद्व्यपदेशः न दोषः तथा च खण्डादयः यावत्स्वरूप भावी गोत्वादि धर्मशब्देन गौरिति व्यपदिश्यमानाः दृश्यन्ते खण्डः मुण्डः पूर्णशृङ्गः इति व्यक्तिविशेषः परन्तु यावदात्मभावी धर्मः गोत्ववाचि शब्देन गोशब्देन खण्डो गौः मुण्डो गौः इति गौः गोविशेषाः उच्यमानाः दृश्यन्ते स्वरूपनिरूपणधर्मत्वात् यावदात्मभावित्वं नाम स्वरूपनिरूपकत्वम् चकारात् ज्ञानवत् आत्मनोऽपि स्वयं प्रकाशत्वेन ज्ञानमिति उपदेशः न दोषः इति समुच्चिनोति इति तत्र यावदात्मभावी धर्मः ज्ञानम् अतः ज्ञानवाचि शब्देन जीवात्मा वक्तुं शक्यते इति एकं समाधानम् चकारेण आत्मैव ज्ञानस्वरूपः अतः
ज्ञानवाची शब्दः ज्ञानस्वरूपस्य स्वयं प्रकाशस्य आत्मनः वाचकः एव। चकारात् ज्ञानवत् आत्मनोऽपि स्वप्रकाशत्वेन ज्ञानमिति व्यपदेशे न दोष इति समुच्चिनोति। तत्र अस्माकम् आचार्यैः अत्रैव चकारेण स्वप्रकाशत्वं ज्ञानत्वम् उभयमेकमेव। स्वप्रकाशत्वम् आत्मनः सूत्रकारेण उक्तम् इति उक्तं वर्तते। तर्हि यत्र ज्ञानशब्दः श्रूयते तत्र उभयथापि वक्तुं शक्यते। सत्यज्ञानम् इत्यत्र ज्ञानगुणकः इति वक्तुं शक्यते, ज्ञानस्वरूपः एवम् उभयथापि वक्तुं शक्यते। परन्तु जन्माद्यधिकरणे सत्यं ज्ञानम् नित्य असङ्कुचितज्ञानैकाकार नित्य असङ्कुचितज्ञानैकाकारं ब्रह्म आह इति उक्तमस्ति। अत्र तत्र ज्ञानाश्रयः उक्तः। ज्ञानम् एकः आकारः यस्य यच्चोक्तुं सुषुप्त्यादिषु ज्ञानाभावात् न ज्ञानस्य स्वरूपानुबन्धिधर्मत्वम् इति। सुषुप्त्यादौ ज्ञानं नास्ति किल, तर्हि ज्ञानं स्वरूपानुबन्धिधर्मः कथं भवितुमर्हति? तार्किकेण पृष्टं। पुंस्त्वादिवत् तु अस्य सतः अभिव्यक्तियोगादिति। पुंस्त्वादिवत् तु अस्य स्वतः अभिव्यक्तियोगादिति। जिज्ञासाधिकरण गूढार्थ संग्रहे तत्र सुखमस्वाप्समिति विचारे इदं सूत्रम् एतत् सूत्रस्य भाष्यं किञ्चित् विचारितम्। तु शब्दः चोदिताशङ्का निवृत्त्यर्थः। एतत् भाष्यं श्रुतप्रकाशिकायामपि इदं तत्र उपात्तं वर्तते। अस्य ज्ञानस्य सुषुप्त्या अस्य ज्ञानस्य सुषुप्त्यादिषु अपि विद्यमानस्य जागर्यादिषु अभिव्यक्तेः सम्भवात् स्वरूपानुबन्धिधर्मत्व उपपत्तिः पुंस्त्वादिवत् इदं ज्ञानं सर्वदा वर्तते। सुषुप्त्यादौ वर्तते, जागर्यादिषु अभिव्यक्तं वर्तते तावदेव। अस्य सतः अभिव्यक्तियोगात् जागर्यादिषु पूर्वमेव सतः जागर्यादिषु अभिव्यक्तियोगात् स्वाभाविकत्व उपपत्तिः स्वाभाविकत्व उपपत्तिः इति योजनीयं। स्वरूप अनुबन्धिधर्मत्व उपपत्तिः पुंस्त्वादिवत् इति। अत्र इदम् उच्यते पुंस्त्वादि असाधारणं किञ्चित्, नाम पुंस्त्वादि असाधारण धातुविशेषः वर्तते। सः धातुविशेषः बाल्यावस्थायामपि अस्ति, यौवनावस्थायामपि अस्ति, वृद्धावस्थायामपि अस्ति, परन्तु बाल्यावस्थायाम् अनभिव्यक्तः सः धातुविशेषः, युवत्वे अभिव्यक्तः वर्तते। तावता अयं धातुविशेषः कादाचित् कः इति वक्तुं शक्यते वा? पूर्वमेव अस्ति। तदेव सप्तधातुमयत्वं हि शरीरस्य स्वरूपानुबन्धी। तत्सप्तधातु त्रिमलं द्वियोनि चतुर्विधाहार वयं शरीरं शरीरस्वरूप व्यपदेशः वर्तते। तत् शरीरं सप्तधातुकं त्रिमलं द्वियोनि इति सर्वं तत्र आयुर्वेदे ज्ञातव्यं वर्तते। चतुर्विध आहारमयं तत् शरीरमिति। सुषुप्त्यादिष्वपि अहमर्थः प्रकाशते इति प्रागेव उक्तम्। तस्य विद्यमानस्य ज्ञानस्य विषयगोचरत्वं तावत् जागर्यादिषु उपलभ्यते। ज्ञायते वा? अत्र ज्ञानं हि स्वप्रकाशं विषयसम्बन्धवेलायां स्वप्रकाशं भवति। विषयसम्बन्धः सुषुप्त्यादौ नास्ति इति कृत्वा ज्ञानं तु न प्रकाशते धर्मभूतज्ञानं। जागृतावस्थायां तु तथा नास्ति। एते च आत्मनः ज्ञातृत्वादयः धर्माः प्रागेव उत्पादिताः। प्रागेव नाम जिज्ञासाधिकरणे विस्तरेण ज्ञातृत्वादयः धर्माः, ज्ञातृत्वम् आत्मनः स्वाभाविक आकारः इति तत्रैव उत्पादितमस्ति। साक्षात् द्रष्टुं संज्ञायाम् इति पाणिनिसूत्रमपि उक्तम्। अतः ज्ञातृत्वमेव जीवात्मनः स्वरूपम्। स चायम् आत्मा अणुपरिमाणः न प्रेत्य संज्ञास्ति इत्यस्ति किल। तदानीं ज्ञानं नास्ति, मोक्षदशायां ज्ञानं नास्ति इत्युक्तं किल इति काणादेन उक्तं। तत्र उच्यते तत्र मुक्तस्य ज्ञानाभावः नोच्यते, संज्ञाशब्दस्य ज्ञानमिति नार्थः। किन्तु एतेभ्यः भूतेभ्यः समुत्थाय तान्येव अनुविनश्यति इति। भूतेभ्यः समुत्थाय
तान्येव अनुविनश्यति इति संसारदशायां भूत अनुविधायित्व प्रयुक्तं यद् जन्मनाशादि दर्शनं भूतेभ्यः अयं समुत्तिष्ठति तान्येव अनुविनश्यति भूतानुविधानं अनुविधान प्रयुक्तं यद् जन्मनाशादि दर्शनं तत् मुक्तस्य न विद्यते तत् मुक्तस्य न विद्यते इति जन्मनाशादि दर्शनं तत् मुक्तस्य न विद्यते नवश्यो मृत्युं पश्यति नरोगं नोद दुःखताम् सर्वं पश्यति सर्वं आप्नोति सर्वशः नोपजन्म स्मरन् इदं शरीरं मनसैतान् कामान् पश्यन् रमते इत्यादि श्रुत्या ऐकार्थ्यात् सर्वं ज्ञातं वा अपश्यो मृत्युं पश्यति नरोगं नोद दुःखताम् सर्वं पश्यति इत्यादिना चिन्तितेन किं लभ्यते जन्मनाशादि दर्शनं नास्ति जन्मनाशादि दर्शनं नाम भूत अनुविधायित्व प्रयुक्तं शरीर संबंध प्रयुक्तं जन्मनाशादि दर्शनं शरीर संबंधे सति जन्म शरीर संबंधाभावे सति नाशः इति यद् दर्शनम् अस्ति तद् संज्ञा शब्देन उच्यते तद् न भविष्यति तथा तत्र वाक्यान्वयाधिकरणे उक्तं समिति एकीकारे एकीकृत्य ज्ञानं नाम भूतैः सह ज्ञानमस्ति तद् ज्ञानं न भवति इत्यर्थः सम्प्रति ज्ञानात्मवादे तस्य सर्वगतत्वे दूषणमाह अत्र सूत्रे ज्ञानात्मवादे विभुत्वपक्षे ज्ञानात्मवादे विभुत्वपक्षे दूषणं जडात्मवादे विभुत्वे च दूषणं जडात्मवादे विभुत्वपक्षे दूषणम् इत्युक्तौ काणादपक्षस्य दूषणं ज्ञानात्मवादे विभुत्वपक्षे दूषणमित्य सांख्यमते दूषणम् एतद्द्वयमपि अत्र सूत्रे उच्यते सम्प्रति ज्ञानात्मवादे तस्य सर्वगतत्वे दूषणमाह इत्यस्ति तत्र प्रथमे पक्षे दूषणं प्रतिजानीते सम्प्रतीति इति ज्ञानात्मवादे इदानीम् अत्र मूले तु किम् अस्ति आरम्भे सांख्यपक्षे दूषणमेव अत्र क्रियते इत्यस्ति व्याख्याने तु उभयमपि वर्तते दूषणद्वयमपि वर्तते नित्योपलब्धि अनुपलब्धि प्रसंगः अन्यतर नियमो वा अन्यथा सर्वगतत्वपक्षे तस्य ज्ञानात्मत्वपक्षे च नित्यम् उपलब्धि अनुपलब्धि सह एव प्रसज्येयाताम् सर्वगतत्वपक्षः स्वीक्रियताम् तस्य ज्ञानमात्रत्वपक्षश्च स्वीक्रियताम् नित्यम् उपलब्धि नित्यम् अनुपलब्धि च भवेत् अथवा उभय प्रसंगः अन्यतर नियमो वा उपलब्धिरेव नित्यं स्यात् अनुपलब्धिरेव नित्यं स्यात् नित्य उपलब्धि अनुपलब्धि सह एव प्रसज्येयाताम् इत्युक्तौ उभयमपि स्यात् अथवा नित्यम् उपलब्धिरेव स्यात् नित्यम् अनुपलब्धिरेव स्यात् कथम् इति चेत् लोके तावत् वर्तमानयोः आत्मोपलब्धि अनुपलब्ध्योः अयम् ज्ञानात्मा सर्वगतः हेतु स्यात् उपलब्धिरेव वा अनुपलब्धिरेव वा उभय हेतु अत्र लोके पश्यन्तु आत्मोपलब्धिः वर्तते आत्म अनुपलब्धिः वर्तते आत्मनः उपलब्धिः आत्मनः अनुपलब्धिश्च वर्तते उभयत्रापि अयं सर्वगतः ज्ञानस्वरूपः आत्मा हेतुः किल हेतुः यदि हेतुः तर्हि उभयोरेव हेतुः स्यात् उभयोरेव उपलब्धिः सर्वदा स्यात् अयं सर्वगतः ज्ञानस्वरूपः अयमेव उपलब्धेर्हेतुः अयमेव अनुपलब्धेरव हेतुः अयं तु सर्वदा तिष्ठति ज्ञानात्मा भवति सर्वगतश्च वर्तते एवञ्च कारणस्य सर्वदा स्थितौ सर्वदा उपलब्धिः स्यात्
अथवा सर्वदा उपलब्धिः स्यात् सर्वदा अनुपलब्धिश्च स्यात् न उपलब्धेरेव अयं हेतुः इत्युक्तौ तर्हि सर्वदा उपलब्धिरेव स्यात् अनुपलब्धेरेव अयं हेतुः इत्युक्तौ सर्वदा अनुपलब्धिः स्यात् तदेव उच्यते उभयहेतुत्वे सर्वदा सर्वत्र उभयं प्रसज्येत यदि उपलब्धेरेव हेतु स्यात् सर्वस्य सर्वदा सर्वत्र अनुपलम्भः न स्यात् अथ अनुपलब्धेरेव सर्वदा सर्वत्र उपलब्धिर्न स्यादिति अस्माकं मते तथा नास्ति शरीरस्य अन्तरवस्थितत्वात् आत्मनः अस्माकं मते आत्मा ज्ञानस्वरूपः अथापि शरीरान्तः वर्तते इति कृत्वा शरीरे एव उपलब्धिर्भवति अन्यत्र उपलब्धिर्न भवति सर्वदा सर्वत्र इत्युक्तं किल सर्वत्र उपलब्धिः आशङ्कितुं न शक्यते सर्वदा उपलब्धिर्भवतु इति प्रश्नः अस्माकं मते न भवति अणुत्वात् सर्वदा उपलब्धिः स्वप्रकाशत्वं तदेव स्वप्रकाशत्वं तु स्वीक्रियते इति कृत्वा सुषुप्तिकालेपि अस्माकं मते उपलब्धिः इष्यते नान्यत्रेति व्यवस्थासिद्धिः तत्र आत्मा सर्वगतः करणायत्त उपलब्धिः स्वीक्रियते ज्ञानात्मत्वं न स्वीक्रियते इति कारणादपक्षः तस्मिन् पक्षेपि सर्वत्र करणानि सन्ति किल आत्मा सर्वगतः सर्वत्र करणानि इन्द्रियाणि सन्ति किल तर्हि सर्वदा सर्वत्र करणैः सम्बद्धः आत्मा इति कृत्वा सर्वदा अत्र ज्ञानं स्यात् अदृष्टनियमः चेत् अदृष्टादेरपि अनियमाद् उक्तदोषः समानः अदृष्टादेरपि अनियमात् नाम अदृष्टादिना नियमः वक्तुं न शक्यते यदि सामग्री लभ्यते तर्हि अदृष्टं नियामकं तु न भवति इति तार्किकमते दूषणं क्रियते अस्तेति भवता कथम् उच्यते तर्हि भवतः शरीरं भवतः करणानि सन्ति मम आत्मनः सम्बन्धीनि न भवन्ति इति कथम् न भवन्ति कथम् अतः सम्बन्धः अस्ति इति भवता उच्यते अतः मम आत्मनः उपलब्धिः सर्वत्र स्यात् सर्वत्र तत्र न भवति इति कथं वक्तुं शक्यते तत्रापि भित्तिरस्ति भवता उच्यते तत्रापि चेतनपदार्थः केचित् सुरेव अदृष्ट भवता एवं वक्तव्यं भोः अदृष्टेन एतत् शरीरे एव एतदात्मनः उपलब्धिः इति वक्तव्यम् अदृष्टं कथं नियामकं भवति दृष्टसामग्री अस्ति अदृष्टं कथं नियामकं भवितुमर्हति अनन्तरं तत्र इदानीम् आत्मनः ज्ञत्वं स्वाभाविकम् इत्युक्तम् इतः परम् अनन्तरम् आत्मनः ज्ञानस्वरूपत्वं च सशब्देन सूत्रकारेण उक्तमेव वर्तते आत्मनः कर्तृत्वम् इदानीम् अस्मिन् अधिकरणे उच्यते कर्तृधिकरणे